आज यह धान्यपूर्णा महालक्ष्मी महामंत्र आपने एक बार भी सुन लिया तो दिवाली से पहले आपकी तिजोरी धन दौलत रुपया और पैसा से भर जाएगा, क्योंकि यह मंत्र देवी महालक्ष्मी की वह दिव्य शक्ति है जो आपके जीवन में समृद्धि, संपत्ति और सुख संपन्नता सुनिश्चित करती है। पुराणों में वर्णन है कि जब पृथ्वी पर धन और समृद्धि की कमी होने लगी तो महालक्ष्मी ने अपने भक्तों को समृद्धि देने के लिए ऐसे कई मंत्रों का मार्गदर्शन किया। उन्हीं मंत्रों में से लिया गया इस महामंत्र का जो भी भक्त पाठ करते हैं या पाठ उच्चारण को श्रवण करते हैं, उनके जीवन से दरिद्रता हमेशा के लिए दूर हो जाती है। उनके घर में अस्थायी रूप से लक्ष्मी निवास करती हैं और जीवन भर सुख, ऐश्वर्य और सौभाग्य बढ़ता रहता है। भक्तों, इस मंत्र के प्रभाव से आपके चारों ओर सकारात्मक ऊर्जा का प्रवाह शुरू हो जाता है। इस मंत्र में मौजूद शक्ति आपके वित्तीय संकट, कर्ज और आर्थिक बाधाओं को तुरंत समाप्त कर देती है। अगर आप कर्ज, ऋण और गरीबी के कारण चिंतित रहते हैं और आप चाहते हैं कि दिवाली से पहले आपके पास अपार धन आए और आपका घर संपन्नता से चमक उठे, तो अपनी चिंताओं को त्याग कर माता लक्ष्मी का ध्यान करते हुए इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुने। जैसे ही आप इसे श्रद्धा भाव से सुनते हैं, महालक्ष्मी आपके घर में आकर अपने आशीर्वाद से आपकी तिजोरी भर देती हैं, क्योंकि यह धान्यपूर्णा महालक्ष्मी महामंत्र है। भक्तों, सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। पद्मिनी पद्मवासां च रत्नाभरण भूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्य भूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरण भूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्य भूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरण भूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्य भूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरण भूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्य भूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरण भूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्य भूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरण भूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्य भूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा।
पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा।
पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा।
पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ
श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा।
पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ
श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा।
पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ
श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ
श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ
श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ
ओम श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। पद्मिनी पद्मवासां च रत्नाभरणभूषितां सुमुखीं प्रसन्नां च वरदां शुभदां शिवां धान्यपूर्णां सदा शान्तां सुवर्णमाल्यभूषितां सा मे ददातु वित्तं च यशः कीर्तिं सुखं ध्रुवम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै सर्वसौभाग्यधनप्रदायै नमः स्वाहा। आगे बढ़ने और हमेशा धन दौलत से परिपूर्ण जीवन के लिए अपने कर्मों को शुद्ध रखें और इस महामंत्र पाठ को 108 दिन तक नित्य दिन एक बार पूरा सुने। मंत्र को लाइक करें, वीडियो को शेयर करें और चैनल को सब्सक्राइब करके इस दरबार की घंटी को जरूर बजाएं। माता लक्ष्मी पर भरोसा रखें, आपका जीवन हमेशा खुशहाल व्यतीत होगा भक्तों।